श्रीमद्भागवत महापुराण महात्म्य मूल मात्र। ओम नमो भगवते वासुदेवाय। कृष्णं नारायणं वन्दे कृष्णं वन्दे व्रजप्रियं कृष्णं द्वैपायनं वन्दे कृष्णं वन्दे त्रिधासुतम्। अथ प्रथमोऽध्यायः सच्चिदानन्दरूपाय विश्वोत्पत्त्यादिहेतवे तापत्रय विनाशाय श्रीकृष्णाय वयं नमः। यं प्रव्रजन्तमनुपेतमपेतकृत्यं द्वैपायनो विरहकातराजुहाव। पुत्रेति तन्मयतया तरवोऽभिनेदोस्तं सर्वभूतहृदयं मुनिमानतोऽस्मि। नैमिषे श्रुतमासीनामविवाद्य महामतिं कथामृतरसास्वादकुशलशौनको ब्रवीत्। शौनक उवाच अज्ञानध्वान्तविध्वंसकोटिसूर्यसमप्रभः सुताख्यायि कथासारं मम कर्णरसायनम्। भक्तिज्ञानविरागाप्तो विवेको वर्तते महान् मायामोहनिराश्वास वैष्णवैः क्रियते कथम्। य घोरे कलो प्रायो जीवश्चासुरतां गतः क्लेशाक्रान्तः शतसैव शोधने किं परायणम्। श्रेयसां यद् भवेत् श्रियः पावनानां च पावनं कृष्णप्राप्तिकर्म शाश्वतसाधनं तद्वदाधुना। चिन्तामणिर्लोकसुखं सुरद्रुस्वर्गसम्पदं प्रयच्छन्ति गुरुप्रीतो वैकुण्ठं योगिदुर्लभं। सुत उवाच प्रीतिः शौनकचित्ते यतो व्यतिविचार्य च सर्वसिद्धान्तनिष्पन्नं संसारभयनाशनं। भक्त्योघवर्णनं यच्च कृष्णसन्तोषहेतुकं तदहं ते विधास्यामि सावधानतया शृणु। कालव्यालमुखग्रासत्रासन्यनाशहेतवे श्रीमद्भागवतं शास्त्रं खलु कीरेण भाषितम्। एतस्मादपरं किञ्चित् मनः शुद्धै न विद्यते जन्मान्तरे भवेत् पुण्यं तदा भागवतं लभेत्। परिचितकथां वक्तुं सवायं संस्थिते सुखे सुधाकुलं क्रियतैव देवा तत्र समागमान्। सुखं नत्ववदन् सर्वे स्वकार्य कुशलासुरा कथासुधां प्रयच्छसो गृहीतैव सुधामिमाम्। एवं विनिमये जाते सुधाज्ञा प्रपीयतां प्रपास्याम वयं सर्वे श्रीमद्भागवतामृतम्। क्व सुधा क्व कथालोके क्व काचः क्व मणिर्महान् ब्रह्मराज विचार्यैव तदा देवान् जहासः। अवकाशताश्च विज्ञाय न ददौ च कथामृतं श्रीमद्भागवती वार्ता सुराणामपि दुर्लभा। राज्ञमोक्षं तथा वीक्ष पुराधाता विस्मित सत्यलोके तुलां बद्ध्वा तोलयत् साधनान्यज। लघुन्यन्यानि जातानि गौरवेण इदं महत् तदा ऋषिगणाः सर्वे विस्मयं परमं ययुः। मेनिरे भगवद्रूपं शास्त्रं भागवतं खलु पठनाश्रवणात् सद्यो वैकुण्ठफलदायकम्। सप्ताहेन श्रुतं सैतत् सर्वथा मुक्तिदायकं सनकादि पुरा प्रोक्तं नारदाय दयापरे। यद्यपि ब्रह्मसम्बद्धात् श्रुतमेतत् सुरर्षिणां सप्ताहश्रवणविधिः कुमारस्तस्य भाषितः। शौनक उवाच लोकविग्रहमुक्तस्य नारदस्य स्थिरस्य च गिरिश्रवे कुतः प्रीतिः संयोगः कुत्र तैः सह। सुत उवाच अत्र ते कीर्तयिष्यामि भक्तियोक्तं कथानकं सुखेन मम स्फुरयत् प्रोक्तं रहस्यं विचार्य च। एकदा हि शालायां चत्वारः ऋषयो मलाः सत्सङ्गार्थं मया समायाता ददेशोस्तत्र नारदं कुमारवचोः। कथं ब्रह्मन्दिनां मुखः कुतश्चित् दत्रो भवान् त्वरितं गम्यते कुत्र कुतश्चागमनं तव। इदानीं सुनिचित्तोऽसि गतवित्तो यथा जनः त्ववेदं मूर्तसङ्गस्य मोचितं वदकारणम्। नारद उवाच अहं तु पृथिवीं यातो ज्ञातो सर्वोत्तमामीति पोषरं च पर्यायं च काशीगोदावरीं तथा
हरिचेतु कुरुक्षेत्रं श्रीरङ्गं सेतुबन्धनम् एवमातिषु तीर्थेषु ब्रह्ममाणितस्ततः न पश्य मुकुटमे चेत् धर्म समन सन्तोषकारणं कलिना धर्मेण धार्यं बाधितार्जुन सत्यं नास्ति तपःशोकं दयादानं न विद्यते उग्रं भैरिणो जीवा भरता कुटवासिनः मन्दाः सुमन्दमतयो मदभाग्यायुपद्रुताः प्राखण्डनिरताः सन्तु विरक्ता पथपरिग्रहाः करुणी प्रवृत्ता गेहे श्यालको बुद्धिदायकः कन्याविग्रहिणो लोभा दम्पतीनां पुत्रकालनकनम् आश्रमायवनेरुदास्तीर्थानि तथा देवता यत्नान्यत्र दुष्टेन स्थानि भूरिता न योगिनैव सिद्धो वा न ज्ञानी सत्क्रियो नरः कलिदावनर नलेनाद्य साधनं भस्मतां गतम् अष्टशूलजनपदाः सीनचूलद्विजातयः कामिन्यः केशशूलिन्यः सम्भवन्ति कलावियाम् एवं पासन कले दोषान् पर्यटनवनि महत् महमयमनं तन्मपन्नो यत्र लीला हरिरभूत तत्राचार्यं ते द्वेष्टं सूर्यदाम तन्मुनीश्वरः एकाच्युतरणे तत्र निसन्न खिन्नमनसा वृद्धो गोपदो पार्श्वे निःश्वसन्तावते तनो शुश्रूषन्ति प्रबोधन्ति रुदति तयोः पुरः दशदेशु निरीक्षन्ते रसितारं निजं बपुः विजमान स्वतः दृष्ट्वा दुराद्गतः सोऽहं कौतुकेन तदन्तिकं मां प्रीत्वा शोचिता बालविबलप्ता ब्रवीद्वचः बालो वाचम् भोः साधो क्षणं तिष्ठमत्यन्तामपि नाशय दर्शनं कमलोकस्य सर्वथा हरं परं बहुधा तव वाक्येन दुःखशान्तिर्भविष्यति यदा भाग्यं भवेत् भूरि भवतो दर्शनं तदा नारद उवाच काशीतुं काव्यमोचिमान् नार्यकाः पदलोचनः वदति समेतारं स्वस्य दुःखस्य कारणं बालो उवाच अहं भक्तिरिति ख्यातः किमो मे तनयो मतो ज्ञानवैराग्यं न मानो कालयोगेन जर्जरो गङ्गाद्याः सहितस्य मत्स्यवादं समागतः तथापि न तु मे श्रियसेवितायाः श्रीरपि इदानीं शृणु मद्वार्तां तपोधन वार्ता मे वितताप्यस्ति तां श्रुता सुगमाव उत्पन्ना द्रविडे साम बुद्धिकरणचकेत गता क्वचित् महाराष्ट्रे गुञ्जरे जीर्णतां गता तत्गुरुकलेर्योगात् पागण्डे खण्डिताङ्गका दुर्बलां चिरं याता पुत्राभ्यां समन्दगाम् मन्दतां वृन्दावनं पुनः प्राप्य नवीनं सुरूपिणी जातां युवती सम्यक् प्रेषरूपा तु साम्प्रतम् इमौ तु सहितावत्र सुतो मे क्लेश्यतः सहस्रमात् इदं स्थानं परित्यज्य विदेशं गम्यते मया जलढ्वं समायातो तेन दुःखेन दुःखिता सां तु तरुणीशं कस्मात् सुतो वृद्धभिमौ कुतः त्रयाणां स्वचारित्वा दैकरित कुतः स्थितं घटते जलढमाता तरुणो तनयाविति अतः शोचामि चात्मानं विस्मयभीष्टमानसा वदयो निधे श्रीमन् भीमन् कारणं चात्र किं भवेत् नारद उवाच ज्ञानेनात्मनि पश्यामि सर्वमेतत् वा नघे न विषादश त्वया कार्यो हरिसमते करिष्यति सूत उवाच क्षणमात्रेण तज्ज्ञात्वा वाक्यमुचे मुनीश्वरः नारद उवाच शृणुष्वा वैता बाले योगं दारुणः कले तेन लुप्तः सदाचार्य योगमार्गतपांसिद जनागासुरायान्ते साठदुष्कर्मचारिणः यः सद्विषेदन्ति प्रयस्यन्ति यसाधवः घाते धैर्यं तु योधे धीमान् स्वाधीनपणितोत्तमा अस्प्रीत्या नवलोक्येयं शेषभारकरिधर वर्षे वर्षे कर्मा जाता मंगलम न पितृष्यते न त्वामपि सुतैः साकं कोऽपि पश्यति साम्प्रतम् उपेक्षिता अनुरागान्धैर्जर्जरत्वेन संस्थिता
वृंदावनस्य शृङ्गात् पुनः तं तरुणेन वा धन्यं वृन्दवनं तेन भक्तिर्नित्यति तत्रज आत्मनो ग्रहता भावान्न जरामपि मुञ्चत किञ्चिदात्मसुखेनेह प्रसुप्तिर्मन्यते नयोः भक्तिरुवाच कथं परीक्षितराज्ञा स्थाप्यतो ह्यश्रुते कले प्रवृत्ते तु खलु सर्वसारकुत्र गतो महान् करुणापर्णश्रीहरिणाप्यधर्मः कथमीक्षते इमं मे संशयमचिन्ते सोद्भाषा सुगताज्ञं नारद उवाच यदि प्रियस्त्वया भागे श्रीमतः श्रवणं कुरु सर्वं वक्ष्यामि ते भद्रे कस्मलं ते गमिष्यति यदा मुकुन्द भगवान् मां त्यक्त्वा स्वपदं गतः तद्दिनात् कलिरायातः सर्वसाधनसम्पादकः दृष्टो दिग्विजयराज्ञा दिनवशरणं गतः न मया मारणीयोऽयं सारङ्ग इव सारभोग यत्फलं नास्ति तपसा न योगेन समाधिना तत्फलं लभते सम्यक् खलु केशवकीर्तनात् एकाकारं कलिं दृष्ट्वा सारवत् सारनीरसं विष्णुरात् स्थापितवान् कलिजानं सुखाय च कुकर्माचरणात् सारः सर्वतो निर्गतो धुना पदार्थाः संस्थिता भूमौ विरहीना चतुषा यथा विप्रैर्भगवती वार्ता गे गे जने जने कारिता गणलोभेन कथा सारस्ततो गतः आत्योग्रह गुरुकर्माणो नास्तिकारोर्वाजनः तेऽपि तिष्ठन्ति तीर्थेषु तीर्थसारस्ततो गतः कामक्रोधमालोभ तृष्णा व्याकुलचेतसः तेऽपि तिष्ठन्ति न तपसि तपः सारस्ततो गतः मनससा जलोभात् दम्भात् पाखण्ड संश्रयात् स्वस्त्रान्नभ्यसनादेव ध्यानयोगफलं गतम् पंडितास्तु कलत्वेन रमन्ते महिषा इव पुत्रस्योत्पादने दक्ष अदक्ष मुक्तिसाधने मयि वैष्णवता कुत्र सम्पदाय पुरः सरा एवं पलयताम प्राप्तो वस्तुसारस्थले स्थले अयं तो योगधर्मो हि वर्तते कास्य दूषणम् अतसो पुण्डिकाक्ष सः ते निकटे स्थितः सूत उवाच इति तद्वचनं श्रुत्वा विस्मयं परमं गता भक्तिरुते वचो भूयः श्रूयतां तच्च शोनक भक्तिरुवाच सुरस्य त्वं हि धन्योऽसि मद्भाग्येन समागतः साधुनां दशं लोके सर्वसिद्धिकरं परम् जयति जगति मायां यस्य कायाधवस्ते वचनरचनमेकं केवलं चाकलय्य ध्रुवपदमपि यातो यत्कृपातो ध्रुवोऽयं सकलकुशलपात्रं ब्रह्मपुत्रं नतास्मि जयति जगति मायां यस्य कायाधवस्ते वचनरचनमेकं केवलं चाकलय्य ध्रुवपदमपि यातो यत्कृपातो ध्रुवोऽयं सकलकुशलपात्रं ब्रह्मपुत्रं नतास्मि। श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवत महात्म्ये भक्तिनारद समागमो नाम प्रथमोऽध्यायः। ॐ परमेश्वराय नमः। सर्वे भवन्तु सुखिनः।